Chapter 12 Kankanashratu Lobhena. Introduction. The animal story is composed in Sanskrit language and has become an integral part of Sanskrit literature, has spread to the whole world. There are two books of collected animal stories in which the Panchtantra, said to be composed by the ethics expert Vishnu Sharma, and Hitopdesha, written by ethics expert Narayana Bhatt, are special. There is full entertainment in these stories with this such a nice kind of underplot is imagined so that the reader becomes clever and shrewd. This storyteller set such a goal that the cleverness and shrewdness acquired by the reader after reading the stories doesn't only become favorable for the profession of politics or ethics, but also it helps him to develop qualitative change in his life. The source of the present chapter is Hitopdesha, the first story taken from the beginning of this immortal book of ethics, which is also famous by the title Labdhapathika Katha, is edited and included here. An old tiger disguises himself as a renouncer and as a donor to trap its prey. This tiger wishes to catch his prey by trapping the innocent through its fascinating talks and announces other animals to go to him to take the golden bangle which is with him. At last, one greedy traveler gets trapped into the tiger's fascinating talks and dies in the end. The tiger has passed all his life by hunting the animals. Now he has no power to hunt in his old age. So he thinks to hunt by attracting them with the bangle. There is the greediness in man in the background of this thought. Knowingly or unknowingly, here one thing becomes prominent that no animal or bird would give into the tiger fascinating talks. Possibility of getting trapped lies only with man because more greed prevails in man rather than animals and birds. The summary of the story is that the traveler would not have lost his life if he had not fallen for the greed of the bangles. अथ प्रासाद पृष्ठे शुकोपिष्टानां राजपुत्राणां पुरस्तात् प्रस्तावक्रमेण पंडितो ब्रवीत भो राजपुत्रः शृणोत् काव्यशास्त्र विनोदेन कालो गच्छति धीमतां व्यसनेन तु मूर्खाणां निद्रया कलहेन वा तत्वन्तां विनोदाय काक कुर्मादीनां विचित्रां कथां कथयिष्यामि राजपुत्रेः उक्तम् आर्यं कथयतु पंडित उवाच शृणोतु यूयम् सम्प्रति मित्रलाभः प्रस्तूयते तत्र इयं प्रथमा कथा कंकडस्य तु लोभेन मग्नः पंके सुदुस्तरे वृद्धव्याघ्रेण संप्राप्तः पथिकः संवृत्तो यथा राजपुत्रः ऊचुः कथमेतत् सोऽब्रवीत् अस्ति दक्षिणारण्ये एकः वृद्धः व्याघ्रः चः स्नातः कुशहस्तः सरस्तीरे ब्रूते भो भोः पानथाः इदं सुवर्णकङ्कणम् गृह्यताम् ततः लोभकुष्ठेन केनचित्पान्थेन आलोचितं यत भाग्येन एततस्म भवति किन्तु अस्मिन् आत्मसन्देहे प्रवृत्तिः न विधेया यतः अनिष्टादिष्टलोभेऽपि न गतिर्जायते शुभा यत्रास्ते विषम संगोमृतं तदपि मृत्यवे किन्तु सर्वत्र अर्थाजन प्रवृत्तो संदेह एव तथा चोक्तम् न संशयम् अनारह्य नरो भद्राणि पश्यति संशयं पुनरारुह्य यदि जीवति पश्यति तन्निरूपयामि तावत् प्रकाशं ब्रूते कुत्र तव कङ्कणं व्याघ्रः हस्तं प्रसार्य दर्शयति पान्थो वदत कथं मारात्मके त्वयि विश्वासः व्याघ्रः उवाच शृणु रे पान्थ प्रागेव यौवन दशायाम् अहम् अवित दुर्वत् आसम् अनेक गो मानुषाणां भगात् मे पुत्राः मृताः दाराश्च वंशहीनः च अहं जातः ततः केनचिद्वा मित्रेण अहम् उपदिष्ट दान धर्म चरतु भवानीति तदुपदेश इदानीम् अहं स्नानशीलः ताता वृद्धः गलितन खंदतः न कथं विश्वास भूमिः मम चेतावान् लोभविरहः येन स्वहस्थम् अपि सुवर्ण कंकणं यस्मै कस्मैचित् दातुम् इच्छामि
त्वं च अतीव दुर्गतः तेन ततुभ्यं दातुं स्यन्तोऽहं तदत्र सरसि स्नात्वा सुवर्णकङ्कणम् इदं गृहाण ततो यावदशो तद्वच प्रीतः लोभात् स्नातुं शरः प्रविष्टः तावन्महाप्के निमग्नः पलायितुम् अक्षमः तं पङ्के पतितं तं दृष्ट्वा व्यग्रोन्वदतः अहः महापङ्के पतितोऽस्मि अतः त्वाम् अहम् उत्थापयामि इत्युक्त्वा शनेरूपगम्य तेन व्यग्रेण धृतः स पान्थो चिन्तयत न धर्मशास्त्रं पठ्यतीति कारणं न चापि वेदाध्ययनं दुरात्मनः स्वभाव एवात्र तथातिरिच्यते यथा प्रकृत्या मधुरं गवां पयः तन्म्या भद्रं न कृतं यदत्र मारात्म्यके विश्वासः कृतः इति चिन्तयेन्वांसो व्यग्रेण धृत्वा व्यापादितः खादित्य च